नित्यास्ते निजुरास्तव सुब्रह्मण्योऽहं सुब्रह्मण्योऽहं सुब्रह्मण्यो त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् गौरीमिमाय सलिलानि नक्षत्रे कपति द्विपति सा चतुष्पति अष्टापति नवपति उभोवशी सहस्राक्षरापरमे व्योमन् गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां वशिते भवरोहिता दये सर्वविद्यानां दक्षिणामूर्तये नमः। सत्तत्पदं प्रियमिन्द्रस्य काम्यं शनिं मेधामयाशिषं नमः सभाभ्यः सभापतिभ्यश्च वो नमः। ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः विषेम देवहितन्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं वा अपवक्तारम् अवश्रोतारम् अवदातारम् अवाधातारम् अवानुचारमवशिष्यम् अवपुरस्तात् अवदक्षिणार्तात् अवपश्चार्तात् अवोत्तरार्तात् अवचोद्वार्तात् अवाधरार्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वस्ततिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयाधीतः त्वं मेहत्रयाधीतः त्वं कालत्रयाधीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवराभवो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलहितं तथा कालेन रुद्धम् एतन्नवरुणस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकर्षिः ऋषिर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं बिभ्राणं वाशमङ्कुशम् अभयं वरदं हस्ते दधानं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धारलुप्ताङ्गं रक्तपुष्पैः सुभोजितं भर्तानुगं विनं देवं जगत्कारणमच्युतम् आविर्भूतं जहिष्ठादो पुरुषात्परम् एवं ध्यायसि यो नित्यं स योगी योगिनां वरः। नमो पुराधपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः। भद्रं दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्योगोधैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यादयिषु शिवतमा शिवं बभोवते धनुः शिवाशरव्यायातमदयानो रुद्रमणया यादे रुद्रशिवादनो रघोरापापकाशिनी तया नस्तनुवासन्दमया गिरिसन्दाभिजागशीः यामिषङ्गिनिषन्दहस्ते विभर्षस्तवे शिवाङ्गिरित्रदाङ्गुरमाहिकं से पुरुषं जगद शिवेन वसधा त्वा गिरिसाक्षावतामसि यथा नः सर्वमिज्जगद यक्ष्मकं स्मना असद अध्यवोदधिभक्ता प्रथमो देव्योऽभिषगे
हयेषु सर्वाञ्जम्भयन् सर्वाश्च यातुधान्यः असौम्यस्ताम्रोवर्णौतपभ्रस्सु मङ्गलः ये चैवागं रुद्रा अभितो दिक्षश्रुतान् सहस्रसोमेशमगं हेडयीमहे असौयो असर्पति नीलग्रीवो विलोहितः उदयनं गोपालदृशन्नदृशन्मुदहार्यः उदयनं विश्वाभूतानि च दृष्ट्वामणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे अथो ये असहत्वानोऽहं तेभ्यो नमः प्रमुञ्चधन्वनस्तमुभयोरात्रियोर्जा याश्चते हस्तैषवः परादाफलवो वव अवदजधनत्वगं सहस्राक्षसदेशुधे निषेध्यसल्यानां मुखाशिवोरस्मणाभव मेद्धन्धनक्कवर्णिनो विचल्यो मानवागम् उदा अणेशन्नस्येषव आभुरस्य निषङ्गतिः यातेः धर्मे भृष्टमहस्ते बभूवते धनुः तया अस्मान् विश्वदस्ममयक्ष्मया परिभुजा नमस्ते अस्मायुधायानाथदाय धृष्टवेः उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान्वनन्त विश्वतः अथो येषुस्तवाने अस्मन्निधेहिताम् नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्वशीमदेवधीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्द्राणां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्र आदये नमो नमः सूताय हत्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमो भुरण्डये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चेर्घोषाय कङ्गेते पत्तीनां पतये नमो नमः कृष्णवीताय धावते तत्त्वनां पतये नमः नमः सहमानाय व्याधिनां व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिनेः पतये नमो नमो निषङ्गिनेषु हिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निजेरवे परिजरायारण्यानां पतये नमो नमः शृगावेभ्यो निघातुं दद्भ्यो मुष्णदां पतये नमो नमो सुमद्भ्यो रक्तञ्जनभ्यः प्रगृह्णानां पतये नमो नमो उष्णीशिने गिरिजराय गुञ्जानां पतये नमो नमैषमद्भ्यो दण्ड्वाभ्यश्च वो नमो नमः आदण्ड्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सिजद्भ्यश्च वो नमो नमो सिद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो जानभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्धन्तेभ्यश्च वो नमो नमो गुणाभ्यश्च ब्रह्मदेभ्यश्च वो नमो नमो गुत्सेभ्यो यत्सपतिभ्यश्च वो नमो नमो व्रादेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो स्वरूपेभ्यश्च वो नमो नमो महाभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः ग्रहेभ्यश्च वो नमो नमः स्तक्षभ्यमर्तगारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः यज्ञभ्यो धन्वगेभ्यश्च वो नमो नमो मृगयोद्धश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मेघट्टमाय च शुभतये च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिशीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्म्याय च संज्ञाय च नमः स्वादस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च नमः श्रोभ्याय च पृथिव्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च नमः श्रवाय च प्रदेशवाय च नमः आशुषेनाय च आशुरथाय च नमः शूराय च अभिन्दुते च नमो वर्मिने च भरोथिने च नमो धीमिने च कवचने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने देशजिमते च नमस्तीक्ष्णे च वेदाय युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च मैथन्दाय च नमः कोप्याय च भट्याय च हर्ष्याय च वर्ष्याय च नमो मेध्याय च विद्युत्याय च नमः ईध्र्याय च दप्याय च नमो वात्याय च रेष्म्याय च नमो वात्म्याय च वास्तुपाय च नमः सोमाय रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे मधाय च दूरे मधाय च नमो हन्त्रे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शृङ्गराय च मयस्कराय च नमः शिवाय च शिखराय च नमस्तेभ्याय च गौर्याय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः उत्तरार्याय च आद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाष्याय च नमः च प्रपथ्याय च नमः केकंशिलाय च क्षयनाय च नमः कवर्तिने च प्रवर्तये च नमो गोष्ठ्याय च गिर्ग्याय च नमः स्तप्याय च गेट्याय च नमः गाट्याय च गक्वरेष्ठ्याय च नमो आगतय्याय च नवेष्ट्याय च नमः पागुंसव्याय च स्याय च नमः शुष्याय च हरिद्याय च नमः लोप्याय च लप्याय च नमः ऊर्व्याय च स्वप्याय च नमः पन्याय च पन्नाभ्याय च नमः पुरमाणाय च भिन्नदे च नमः आख्यदे च प्रख्यदे च नमः वर्गिरिकेभ्यो देवानागं हृदयेभ्यो नमः वक्षीरकेभ्यो नमः विचिन्वत्केभ्यो नमः आयर्हतेभ्यो नमः आमीमत्केभ्यः द्राभेन्धसत्पदे चरित्रनीललोहिता येषां पुरुषाणामेषां पशूनां माभेन्मा लोमो येषां किञ्चनामपदे याते रुद्रशिवातनो शिवा विश्वाभेषजी शिवा रुद्रस्य भेषजी दयामामृजीवसे इमागं रुद्राय तपसे कपर्दिने क्षेत्वीराय प्रभरामहे मतिं यजानस्समसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्नलादुरम् मृडानो रुद्रादुरो मे सिद्धि क्षेत्वीराय नमसा विधेमदे यक्षञ्जयोश्चमरुराय जय पिता तदस्यामधुरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानवक्षन्दमुदमानवक्षिता मानवधीः पितरं मादमातरं प्रियं मानस्तनुवो रुद्ररीर्षः मानस्त्वागेतनहे मान आयुष्मानो दोषमानो श्रेषरीर्षः वीरान्मानोद्रभामितोऽवधीरभिष्मन्दो नमसा विधेमदे आरात्ते गोघ्नवदपोर्षण्ये क्षेर्वीराय सुनमस्मेते अस्तु रक्षाजनायदेव प्रवकृधाजनः शर्म यच्छद्विपर्हाः गृहेष्वदण्डर्तहदङ्गिवाणं प्रहन्नभिमुपहत्तमुग्रं मृडाजरित्रे रुद्रस्तवानोऽन्यन्ते अस्मन्निपन्तु सेनाः परिणो रुद्रस्य हेतुरुणत्वपरित्वेषस्तुर्मदृढायोः अवरथिलामघवभ्यन्तरण्वमेघस्तोगायतनयाय मुदया नीधुष्टमशिवतमशिवोनः सुमना भवान् परमे वृक्ष आयुधन्निधाय कृत्तिम्बसानाजरभिनागं बिभ्रदागिः विगिरतविलोहित नमस्ते अस्तु भगवान् याते गात्रगं हेतयोन्यमत्मन्निवबन्धुताः सहस्राणि सहस्रदा बाहुवस्तव हेतयः तासामीशानो भगवपरादीनामुखाकृति सहस्राणि सहस्रशो ये दुर्गादिभूम्यां तेषां सहस्रयोजने मधन्वानि तन्मसि अस्मिन् महत्यर्णवेयं गरिक्ले भवाधि नीलग्रीवा श्रीकण्ठाः सर्वाधाक्षमाचराः नीलग्रीवा श्रीकण्ठादिवगं रुद्रा उपश्रुताः ये वृक्षे हृत्यञ्जला नीलग्रीवा विलोहिताः ये भूतानामधिपतियोऽवधिकाधकवर्तिनः ये अन्ये शोधन्ति पात्रेषु विपतो जनानि ये पठाम्बतिरक्षयैर्भुधाय ये तीर्थानि प्रचलन्ति शृगावन्तो निषङ्गिनः एतावन्तश्च भूयागुंसश्च दुषो रुद्रावितस्थिरे तेषागुं गात्रयोजने प्रधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याञ्जेऽन्तरिक्षे ये दिव्येषामन्नं वादो वर्षमिदमस्ति दश प्राचेन्दश दक्षिणा दश प्रदेशेन्दशो दीचेन्दशोद्वास्तेभ्यो नमस्ते नो मृयन्तु देयं विष्णोयश्च नो द्वेष्टितं भोजं ते दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्योर्मुक्षीयमामृतादि यो रुद्रोऽग्नौ योऽप्सयोरुधीषु यो रुद्रो विश्वाभुवनामवेशरस्मै रुद्राय नमो अस्तु अपुष्टहीयस्तुधन्वायो विश्वसक्षेर्भेषजस्य यक्ष्वामहेतो मनसाय रुद्रन्नमोऽभिर्देवमसुबन्धुवस्य अयं मे हस्तो भगवान् इयं मे भगवत्तरः अयं मे विश्वभेर्योऽयं शिवाभिमर्शनः
एते सहस्रमयिमम्बाशामृत्यामृत्यायन्तवे यज्ञस्य मायया सर्वानवेदामहे मृत्यवे स्वाहा ॐ नमो भगवते सदाशिवाय रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसिर्नोमापि शान्तकः देनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः यादवेन्द्रे सुनवां सोमवराति यजोनिदः द्वेदः सनत्परिषद् दुर्गानि विश्वानावे वसन्तं दुरितार्तिग्निः तामग्निवर्णान् तपसाज्वलतीं वैरोजनीं कर्मफलेन जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुदरसुदरसे नमः अग्ने त्वं बालयानं व्योऽस्मान् स्वस्तभिरति दुर्गानि विश्वान् पूश्च प्रभे बहुलान उर्वे भवालोकायतनयाय श्रियोः विश्वानि नो दुर्गाः जातवेदस्ते त्वन्ननावा दुर्गानि वर्षि अग्ने त्रिवन्मनसागणानोऽस्मानं बोध्यपिता तनूनां कृतनाशितकं सामानमुग्रमग्निमोहवेम परमान् सधस्तात् सनः परिषद् दुर्गानि विश्वाक्षामद्देवादिदुर्गाग्निः पद्माशकमेभ्यो अध्वरेषु धनाश्च होतानं यस्य सत्सि स्वाञ्छाग्ने धर्मं विप्रय स्वात्मभ्यञ्जसो भगवाय च स्व गोभिर्दुष्टमयिमाणिक्नन्दरेन्द्रविण्णोरणसञ्चरेम आगत्य पृष्ठविलम्बधानो वैष्णवे लोकेहिमावेत्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमरवकामिनीं यस्यां हिरण्यं विद्येयं कामश्वं पुरुषानः अश्वपूर्वामथमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवेन्द्रलतां कां सोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं मन्ये स्थितां पद्मवर्णान्तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदानां तां पद्मनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सदां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानि सन्तु मायान्तरायाश्च भाग्याः लक्ष्मीः उपैतवान् देवतः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मिन् कीर्तिमध्यं ददातु मे क्षुद्विवासामलाञ्जेष्ठां लक्ष्मीर्नाथयाम्यहम् अभूतिमदमर्धिं च सर्वाण्यनुदमे गृहात् गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्गरीषणीम् ईश्वरीकं सर्वभूतानां दामिहोपक्वये श्रियं मनसः काममाकोतिं वाजसत्यमश्निमहि वसूनां लोकमन्येश्वरी श्रीश्वेतायशः कर्तमेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वा श्रियमे कुले मातरं पद्ममालिनीम् आपस्वजङ्गुलसिंहालिचक्लीतवशमे गृहे निजदेवीं मातरं श्रियं वाधे मे कुले आर्द्रां पुष्करणीं पुष्टिकुसुवर्णां हेममालिनीं सूर्यां हेमयीं लक्ष्मीं जातवेदो महावः आर्द्राम्यकरणीं व्यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनोगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानः महादेवी विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीर्वक्षस्वमायुष्यमारोग्यमामि धाक्षोभामानं महीयते धान्यं धनं वशं बहुलाभं तदसमो वत्सरं दीर्घमायुः प्रणो देवी सरस्वती वाजेभिर्वाजिनीमती धीनाम वित्र्यवलो आनो दिवो बृहतः पर्वतादा सरस्वती यदागन्धयज्ञम् अवं देवी कृष्णानाघदाजी शक्मान् नवमाजमुषते शृणोतु भावीरवी कन्याचित्राय सरस्वती लीलमत्नेधियन्तात् नाभिरक्षेत्रगणं शरणं सुलोचातुरादर्शं कृते शर्मयकं सत् इमायुवानायुष्मदानमोभिः प्रतिस्तोमं सरस्वती जुषस्वा तव शर्मन् प्रेतमे तथानाः उपस्थेयाम शरणं यस्ते स्तनशस्योलयोमयो भूः येन विश्वा पुष्यशिवार्याणि यो रत्मधावसुविद्रे सुदद्रः सरस्वती नमियथानवेगः सरलतर्कभिनोने शिवस्यः आपस्परे पयसामानाधरे योचनसख्यावेश्या च मात्वक्षेत्रा निरणानि गन्म एकमुन्मे प्रविशेषायुवार्जुने साणिगिरीनान्तविषेभिरोन्विभिः पाणावदग्धीवसेतव्यक्तभिः सरस्वती माविवासेमधीतिभिः
वाग्देवी विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् आदित्याय सौर्याय मंगलाय बुधाय च शुक्रशनिभ्यश्च राहवे केतवे नमः ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नादि भवे भवस्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविहरणाय नमो बलविहरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो रघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदये उमापदये पशुपदये नमो नमः आभिर्येभ्यो नमो नमाप्याय हरिवो वर्धमानः यदा सोदृढ्यो मयि गोत्तरुजाति भूयन्तमासो अदले स्याम ब्रह्म प्रावादिष्मदन्नो मासीत् ॐ शान्ति शान्ति शान्तिः